शाबरी कवचम्। अथ ध्यानम्। ॐ नमो भगवते वीरभद्राय विरूपाक्षिं निकुम्बिनी षोडशी उपचारिणी वरोतिनी मांसचर्विणी चैं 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 चामलराये धनं धनं कम्पं कम्पम् आवेशय त्रिलोकवर्ती लोकदाये सहस्रकोटिदेवानाम् आकर्षय आकर्षय नवकोटिगन्धर्वाणाम् आकर्षय आकर्षय हंसः हंसः सोऽहं सोऽहं सर्वरक्षा कुरु कुरु। मां रक्षा भूतभ्यो रक्षा ग्रहभ्यो रक्षा पिशाचभ्यः रक्षा शाकिनीति रक्ष डाकिनीति रक्ष अप्रत्यक्ष प्रत्यक्ष रिष्टिभ्यो रक्ष रक्ष महाशक्ति रक्ष कवचशक्ति रक्ष रक्षं ओजवालं गुरुवालों प्रस हनुमन्त रक्ष श्रीमन्नाथ गुरुत्रयं गणपतिं पीठत्रयं भैरव सिद्धढ्य बटुकत्रयं पदयुगं धीतित्रकमण्डलं वैराटाष्ट चतुष्टयं चप्नकं वैरावलीपञ्चकं श्रीमन्नालिनी मन्त्रराजसहितं वन्दे गुरोमण्डलम् इति ध्यानम्। अथ प्रार्थनाम्। ॐ ह्रां ह्रीं ह्रों क्षां क्षीं क्षों कृष्णक्षेत्रपालाय नमः। आगच्छ आगच्छ बली सर्वग्रहशमनं मम कार्य कुरु कुरु स्वाहा। ॐ नमो ह्रीं श्रीं क्लीं ऐं चक्रेश्वरी शङ्खचक्रगदा पद्मधारिणी मम वाञ्छितसिद्धि कुरु स्वाहा। ॐ नमो कमलवदनमोहिनी सर्वजनवशकारिणी साक्षात् सूक्ष्मस्वरूपिणी यन्मम वशगा ॐ सुरातुरा भवेयु स्वाहा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। अरुणकिरणजालं रञ्जिता सावकाशा विद्रुतजपमाला विटिका पुस्तकहस्ता इतरकरकराढ्या फूलकल्लारहस्ता निवसतु हृदये बाला नित्यकल्याणशीला। अथ शाबरी कवच जपे विनियोगाः। अथ शाबरी कवचम्। ॐ सर्वविघ्ननाशाय सर्वारिष्टनिवारणाय सर्वसौख्यप्रदाय बालानां बुद्धिप्रदाय नानाप्रकारधनवाहनभूमिप्रदाय मनोवाञ्छितफलप्रदाय रक्षां कुरु कुरु स्वाहा। ॐ गुरवे नमः। ॐ श्रीकृष्णाय नमः। ॐ बलभद्राय नमः। ॐ श्रीरामाय नमः। ॐ हनुमन्ते नमः। ॐ शिवाय नमः। ॐ जगन्नाथाय नमः। ॐ बद्रीनारायणाय नमः। ॐ दुर्गादेवे नमः। ॐ सूर्याय नमः। ॐ चन्द्राय नमः। ॐ भौमाय नमः। ॐ बुधाय नमः। ॐ गुरवे नमः। ॐ भृगवे नमः। ॐ शनीश्वराय नमः। ॐ राहवे नमः। ॐ पुच्छनायकाय नमः। ॐ नवग्रहरक्षां कुरु कुरु नमः। ॐ मन्यवरं हरिहरादय एवं दृष्ट्वा दृष्टेषु हृदयं त्वयि तोषमीतिः किं विक्षिप्तेन भवता भुवि येन न्यान्यः कश्चित् मनोहरति नाथ भवानत एहि। ॐ नमः श्रीमन्बलभद्रजय विजय पराजित भद्रं भद्रं कुरु कुरु स्वाहा। ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सर्वविघ्नशान्ति कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीबटुकभैरवाय आपदुद्धारणाय महानुभष्याय स्वरूपाय दीर्घारिष्टविनाशय विनाशय नानाप्रकारभोगप्रदाय मम सर्वारिष्टं हन हन पच पच हर हर कच कच राजद्वारें जयं कुरु कुरु व्यवहारे लाभं वर्धय वर्धय रणे शत्रुं विनाशय विनाशय अना आपत्ति योगं निवारय निवारय सन्तति उत्पत्ति कुरु कुरु। पूर्ण आयुः कुरु कुरु स्त्रीप्राप्ति कुरु कुरु फट् स्वाहा। ॐ नमो भगवते वासुदेवाय नमः। ॐ नमो भगवते विश्वमूर्तये नारायणाय श्रीपुरुषोत्तमाय रक्ष रक्ष युष्मदधीन प्रत्यक्षं परोक्षं वा अजीर्ण पच पच विश्वमूर्ते अरीन हन हन एकाहिक द्वाहिक त्राहिक चातुर्थिक ज्वरं नाशय चतुर्दिकान्तवातान् अष्टदशक्षयरोगानम् अष्टदश कुष्ठान् हन हन सर्वदोषान् भञ्जय भञ्जय तत्सर्वनाशय नाशय शोषय शोषय आकर्षय आकर्षय मम शत्रुं मारय मारय उच्चाटय उच्चाटय विद्वेषय विद्वेषय स्तंभय स्तंभय निवारय निवारय विघ्नान् हन हन दह दह पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विश्रावय। चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हन हन परविद्या छेदय छेदय चतुर्षिति चेटकान् विस्फोटय नाशय नाशय वातशिलाभिहत दृष्टीन सर्पसिंहव्याघ्र दीपत्यतस्पादान् अपरे बाह्यन्तर दिव्यन्तरिक्षगान् अन्यानपि कष्टदेशकालस्थान् सर्वान् हन विषममेघनदीपर्वतादीन् अष्टव्याधीन् सर्वस्थानानि रात्रिदिनपथग गोचरान् वशमानय वशमानय सर्वोपद्रव नाशाय नाशाय परसैन्यं विदारय विदारय परचक्रं निवारय निवारय दह दह रक्षं कुरु कुरु। ॐ नमो भगवते ॐ नमो नारायणं फट् स्वाहा। ठः ठः ॐ ह्रां ह्रीं हृदये स्वदेवता एषा विद्या महानाम्नी पुरा दत्ता शतक्रतुः असुरान् हन्तु हत्वात्तान् सर्वाश्च बलिदानवान् यः पुमान् पठ्यते नित्यं वैष्णवीं नियतात्मवान् तश्च सर्वान् हिंसति यश्चा दृष्टिगतं विषम् अन्या दृष्टिविषं चैव न देयं सङ्क्रमे ध्रुवं सङ्ग्रामे ध्यारत्यङ्गे उत्पादशमने स्वयं सौभाग्यं जायते तस्य परं नत्र संशयाः हुते सद्यो जयस्तस्य विघ्नं तस्य न जायते किमत्र भवनोक्तेन सर्वसौभाग्यसम्पदाः लभते नत्र सन्देहो न्यन्यथा नदीते भवेत् गृहीतो यदि वा यत्नं बालानां विविधैरपि शीतं चोष्णतां यति उष्णाः शीतमयो भवेत् न्यन्यथा सुते विद्यां यः पठेत् कथितां मया भूजपत्रे लिखितयन्त्रे गोरोचनमयेन च इमा विद्यां शिरोबन्धात् सर्वरक्षां करोतो मे। पुरुषात्वा नार्यहस्ते बद्ध्वा विचक्षणः यद्रवन्ति प्रणशन्ति धर्मतिष्ठति नित्यशाः सर्वशत्रुं भयं यति शीघ्रं च ते पलायिताः। ॐ ऐं ह्रीं क्लीं श्रीभुवनेश्वरे ॐ श्रीभैरवाय नमो नमः। अथ श्रीमातङ्गी भेदा द्वाविशाक्षरो मन्त्राः समुख्यया स्वाहतो वा हरि ओम् उच्छिष्टदेवै नमः। डाकिनी सुमुखी देवी महापिशाचिनी। ॐ ऐं ह्रीं ठः ठः द्वाविशत्। ॐ चक्रीधरायः अहं रक्षां कुरु कुरु सर्वबाधाहरिणी देवी नमो नमः। सर्वप्रकारबाधाशमनम् अरिष्टनिवारणं कुरु कुरु फट्। ॐ श्री ॐ कुब्जिका देवी ह्रीं ठः स्वः शीघ्रम् अरिष्टनिवारणं कुरु कुरु देवी शाबरी क्रीं ठः स्वः शारीरिकं भेदाहं मायाभेदः पूर्ण आयुः कुरु हेमवती मूलरक्षां कुरु चामुण्डायै देव्यै नमः। शीघ्रं विघ्ननिवारणं सर्ववायुकप पित्तरक्षां कुरु कुरु भूतप्रेतपिशाचन घातय जातोतो नाशमनं कुरु सती सरस्वती चण्डिका देवे गलं विस्फोटकान् विक्षिप्ते शमनं कुरु महाज्वरक्षयं कुरु स्वाहा। सर्वसामग्री भोगं सत्यं दिवसे दिवसे देहि देहि रक्षां कुरु कुरु क्षणे क्षणे अरिष्टनिवारय दिवसे दिवसे दुःखहरणं मङ्गलकरणं कार्यसिद्धिं कुरु कुरु। हरि ओं श्रीरामचन्द्राय नमः। हरि ओं भूर्भुवस्सः चन्द्रतारा नवग्रहशेषनागपृथ्वी देवी आकाशनिवासिनी सर्वा अरिष्टशमनं कुरु स्वाहा। आयुरारोग्यैश्वर्यवित्तं ज्ञानं यशोबलं नाभिमत्र जले स्थित्वा सहस्रपरिसङ्ख्यया जपेत्कवचमिदं नित्यवाचा सिद्धिर्भवेत्ततः। अनेन विधिना भक्त्या कवचसिद्धिश्च जायते। शतमावर्त्यध्यस्तमुच्यते नत्र संशयाः। सर्वव्याधिभयस्थाने मनसाश्यतो चिन्तनं राजानो वशतां यति सर्वकामार्थसिद्धये। अनेन यथाशक्तिपाठेन शाबरी देवी प्रियतां नाम। शुभं भवतु इति शाबरी कवचम्।